ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य उणादिप्रकरणस्य तृतीयं पादं पठन्तः स्मः। पादस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे सर्वादौ वयं सूत्रं पठितवन्तः दुदनिभ्यां दीर्घश्च इति। तत्र दु अपि च तन् आभ्यां धातुभ्यां तत्र क्त इति प्रत्ययः भवति, दीर्घः च धातोः भवति। तत्र दूतः तातः इति रूपद्वयं साधितं। तदनन्तरं जेर्मुट् चोदात्तः इति अग्रिमं सूत्रं पठितं। जिधातोः क्तप्रत्ययः भवति, तस्य मुडागमः च भवति। जीमूतः इति रूपं साधितं। ततः लोष्टपलितौ इत्यनेन सूत्रेण लोष्ट इति पलित इति च क्तान्तं शब्दद्वयं निपातितं पठितं। लोष्टं पलितम् इति उदाहरणद्वयमत्र पठितं। ततः हृष्याभ्यामितन् इति अग्रिमं सूत्रं पठितं। हृ अपि च श्यै आभ्यां धातुभ्याम् इतन् इति प्रत्ययः भवति। हरितः श्येतः इति वर्णभेदार्थे उदाहरणद्वयं तत्र पठितं। ततः रुहेरश्च लोवा इति सूत्रं पठितं। रुहधातोः इतन् प्रत्ययः भवति, रेफस्य लत्वञ्च विकल्पेन भवति इति पठितं। रोहितः लोहितम् इति उदाहरणद्वयं तत्र दृष्टं। ततः पिशेः किच्च इति अग्रिमं तत्र सूत्रम् अस्माभिः पठितम्। अत्र पिश धातोः इतन् प्रत्ययः भवति, स च किद्वद् भवति इति कृत्वा लघुपदः गुणः न भवति। अतः पिशितं मांसम् इति रूपं तत्र साधितं। ततः श्रुदक्षिस्पृहिगृहिभ्य आय्यः इति अग्रिमं सूत्रं पठितं। श्रु इत्यादयः ये धातवः वर्तन्ते तेभ्यः परतः आय्य इति प्रत्ययः भवति इति अर्थः तत्र सूत्रस्य दृष्टः। शवाय्यः, दक्षाय्यः, स्पृहयाय्यः, गृहयाय्यः इति उदाहरणानि तत्र विभिन्नेषु अर्थेषु दृष्टानि। ततः दिदिशाय्यः इति उदाहरणं पठितं। दधातेर्द्वित्वम् इत्थं शुक् च अत्र निपात्यते इत्युक्तं। मित्र इव यो दिदिशाय्यः इति तत्र उदाहरणवाक्यं दृष्टं। ततः वृण्य एण्यः इति अग्रिमं सूत्रं पठितं। वृण्यधातोः एण्य इति प्रत्ययः भवति। सूत्रस्य अर्थः दृष्टः। वरेण्य इति रूपं तत्र अस्माभिः साधितं। ततः स्तुवः क्सेय्यश्छन्दसि इति सूत्रम् अग्रे पठितं। स्तुधातोः क्सेय्यप्रत्ययः भवति छन्दसि। स्तुषेय्यम् इति रूपं तत्र साधितं। ततः राजेरन्यः इति सूत्रं पठितं। राजधातोः अन्यप्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। राजन्यः इति वन्यर्थे रूपं साधितं। ततः श्रीरम्योश्च इति सूत्रं पठितं। श्रीधातोः रमधातोः च अन्यप्रत्ययः भवति इति अर्थः दृष्टः। शरण्यं रमण्यम् इति रूपद्वयं तत्र साधितं। ततः अर्तेर्निच्च इति सूत्रं पठितं। ऋधातोः अन्यप्रत्ययः भवति, स च नित् भवति। गुणादिकं कृत्वा अरण्यम् इति रूपं साधितं। ततः पर्जन्यः इति सूत्रेण पर्जन्य इति शब्दः अन्यप्रत्ययान्तः निपातितः। शस्य च जत्वं तत्र निपातितं। पर्जन्यः इति शक्रमेघयोः अर्थयोः रूपं साधितं। ततः वदेरान्यः इति सूत्रं पठितं। वदधातोः आन्यप्रत्ययः भवति। वदान्यः इति त्यागिवाग्मिनोः अर्थयोः रूपम् अस्माभिः साधितं। ततः अमिनक्षियजिवधिपतिभ्योऽत्रन् इति रूपं साधितम्। अम्यादिभ्यः अत्रन् इति प्रत्ययः भवति इति अर्थः दृष्टः। क्षन्तव्य इति सूत्रं पठितम्। अस्य अर्थः अम्यादिभ्यः अत्रन् भवति इति दृष्टः। उदाहरणानि तु क्रमशः अमत्रं, नक्षत्रं, यजत्रः, वधत्रं, पतत्रम् इत्यादीनि दृष्टानि। ततः गडेरादेश्च कः इति अग्रिमं सूत्रं पठितं। गडधातोः अत्रन् इति प्रत्ययः भवति, अपि च आदेः
धातोः गकारस्य ककारादेशश्च भवति कडत्रम् इति डलरयोः एकत्वस्मरणात् कलत्रम् इत्यपि भवति इत्यपि उक्तं। ततः व्रिञश्चित् इति सूत्रं पठितं। व्रिञधातोः अत्रन् इति प्रत्ययः भवति, तस्य च चिदुत्भावः भवति इति पठितं। ततः सुविदेः कत्रः इति अग्रिमं सूत्रं पठितम्। परन्तु व्रिञश्चित् इत्यस्य उदाहरणं वरत्रा इति पठितं। अग्रिमं सूत्रं सुविदेः कत्रः इति पठितं। सुपूर्वकात् विदधातोः कत्र इति प्रत्ययः भवति। सुविदत्रम् इति रूपं तत्र कुटुम्बार्थे साधितं। ततः कुटुम्बकार्थे साधितं। ततः कृतेर्नुं च इति सूत्रं पठितं। कृतधातोः कत्र प्रत्ययः भवति, धातोः नुमागमः भवति इति सूत्रस्य अर्थः दृष्टः। कृन्तत्रम् इति रूपं लाङ्गलार्थे अस्माभिः साधितं। ततः भृमृदृषि यजि पर्वि पच्यमि तमि नमि हर्येभ्यः अथ च इति सूत्रं पठितं। दशभ्यः एभ्यः भृ इत्यादिभ्यः अथ च प्रत्ययः भवति। अतः क्रमशः अत्र भरतः, मरतः, दर्शतः, यजतः, पर्वतः, अमतः, तमतः, नमतः, हर्यतः इत्यादीनि क्रमशः उदाहरणानि अत्र साधितानि। ततः अग्रे सूत्रं पठितं पृषिरञ्जिभ्यां कित् इति। तत्र पृष अपि च रञ्ज इति आभ्यां धातुभ्याम् अतच् इति प्रत्ययः भवति, तस्य च किद्वद्भावः भवति। अतः पृषतः रजतम् इति उदाहरणद्वयं तत्र अस्माभिः साधितं। ततः खलतिः इति सूत्रेण खलतिः इति शब्दः निपातितः साधितः। तत्र स्खलतेः सलोपः अच् प्रत्ययान्तस्य इत्थं च निपात्यते। निष्केशशिराः यः भवति सः खलतिः भवति। तदनन्तरं शींशपिरुगमि वञ्चि जी विप्राणिभ्योऽथः इति अथ प्रत्ययविधायकं सूत्रं शी इत्यादिभ्यः धातुभ्यः पठितं। ततः तत्र शयथः, शपथः, रवथः, गमथः, पथिकः, गमथः, ततः वञ्चथः इमानि रूपाणि पठितानि। तत्र वन्दिति पाठे तु वन्दथः इत्यपि भवति इति उक्तं। तत्र जीवथः, प्राणथः, बाहुलकात् तत्र उक्तं क्षमिदमिभ्यामपि भवति। अतः शमतः, दमथः इत्यपि रूपद्वयं भवति। ततः भ्रियश्चित् इति अग्रिमं सूत्रं पठितं। तत्र भृधातोः अथ प्रत्ययः स च चित् भवति। भरतः लोकपालः इति उदाहरणं तत्र साधितं। ततः रुदिविदिभ्याम् इति सूत्रं पठितम्। आभ्यां नाम रुदिविदिभ्याम् अथ इति प्रत्ययः भवति, तत्र ङित् भवति। अतः रुदथः विदथः इति रूपद्वयं साधितं। ङितकरणात् लघुपदगुणाभावः तत्र दृष्टः। ततः उपसर्गे वसः इति सूत्रं पठितम्। उपसर्गे पूर्वपदे वसधातोः अथ प्रत्ययः भवति। आवसतः संवसतः इति रूपद्वयमत्रापि साधितं। ततः अत्यविचमितमि नमिरभिलभि नभि तपि पतिपनिपणिमहिभ्यः असच प्रत्ययविधायकमिदं सूत्रं पठितं। 13 एते धातवः वर्तन्ते अत्यादयः, तेभ्यः असच् इति प्रत्ययः भवति। अतः क्रमशः प्रकृते अतसः, ततश्च अवसः, चमसः, तमसः, रभसः, लभसः, नभसः, तपसः, पनसः, पणसः, महसम् इत्यादीनि उदाहरणानि दृष्टानि। येषां च अर्थाः अपि तत्र अस्माभिः दृष्टाः। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन्। रुदिविदिभ्यां ङित् रुद्र अश्रुविमोचने विदज्ञाने आभ्यामथ प्रत्ययो ङित् स्यात्। रुदथ इति ङित्वान्न गुणः उपसर्गे वसेः उपसर्गे उपपदे वसद् निवासे अस्मादथ स्यात्। आवसत् इति आङि उपपदे वसेः प्रत्ययः। अत्यविचमितमि अथ सातत्यगमने अवरक्षणादौ क्षमादने तमुकाङ्क्षायां णमप्रहत्वे शब्दे रभराभस्य डुलभष्प्राप्तौ नभहिंसायां तपसन्तापे पतृगतौ पणव्यवहारस्तुतौ च पणच महपूजायां
एभ्यः असच प्रत्यय इत्यर्थः। अतस इति अतसि स्यादुमा क्षुमा इत्यमरः गौरादित्वानि शेषं स्पष्टम् इति। एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे उणादिप्रकरणस्य तृतीयस्य पादस्य पञ्चमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्य तृतीयस्य पादस्य तत्र षष्ठः पाठः आरब्धः भवति। अग्रिमं सूत्रम् अस्माभिः अधुना पठ्यते। तच्च भवति वेयस्तुट् च इति। तत्र वेयः इति प्रथमान्तं भवति, क्षन्तव्य पञ्चम्यन्तं भवति, तुट् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। तत्र अत्यविच्यमितमित्यादिसूत्रात् असच् इत्यनुवर्तते। नाम गतसूत्रमेव यद् अस्माभिः पठितं तत्रैव अतस्प्रत्ययः वर्तते। सूत्रार्थः भवति, व्याख्यातः कथयति, मीयतन्तुसन्ताने अस्मात् अतत्सच् स्यात् प्रत्ययस्य तुडागमश्च इत्यर्थः इति। लक्ष्यं वेतसः इति वर्तते। तत्र कथयति, ननु वेतस् इति वक्ष्यमाणम् असङ्गतम्। कुतः? आदेच इत्यात्वस्य, नाम आदेच उपदेशेषिति इत्यनेन आत्वस्य दुर्वारत्वात्, तथा चेत् वातसः इति भवेत्। इत्यत आह बाहुलकादिति मूले उक्तं खलु, बाहुलकादात्वा भावः, बाहुलकात् प्रकृते आत्मन्न प्रवर्तस्य अभावः भवति इति भावः। वेतसः इति सिद्ध्यति। ततः अग्रिमं सूत्रं भवति, वहियुभ्यां णित् अपि च वंशविशेषस्य, गते सूत्रे उदाहरणं दृष्टं खलु, वेतसः वृक्षः भवति खलु, तस्य नामान्तरमिदं भवति। अस्तु, अग्रिमं सूत्रं वहियुभ्यां णित् इत्यस्ति। वहियुभ्याम् इति पञ्चम्यन्तं, पञ्चमी द्विवचनान्तं, णित् इति प्रथमान्तं भवति। तत्र तदेव अत्यविचमीत्यादिसूत्रात् अतस् इति अनुवर्तते, क्षन्तव्य असच् इति अनुवर्तते। असच् प्रत्ययः सः। पूर्वमपि अतस् इति उक्तं चेत् तत् परिष्करणीयं। व्याख्यातसूत्रार्थं कथयति, वः प्रापणे युमिश्रणे आभ्याम् असच् प्रत्ययः सच णित् इत्यर्थः। णित्करणं तु वृद्ध्यर्थं। यतः तत्र वः धातोः वाहसः अजगरः, णित्वात् उपधः वृत्तिः इति कथयति। अग्रे च कथयति व्याख्याता, शयुर्वाहस इत्युभौ इत्यमरः युधातोः यावसः तृणसङ्घातः इति। णित्वात् वृद्धिः, नाम युस्थाने औ इति वृद्धिः भवति, तस्य आवादेशः भवति। अतः प्रकृते यावसः इति रूपं सिद्धं भवति। तृणानां समूहविशेषः यावसः इत्युच्यते। अग्रे सूत्रं भवति, वयश्च इत्यस्ति। वयः इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति। तत्र प्रकृते अपि अत्यविचमीत्यादिसूत्रात् असच् इति अनुवर्तते। तदेव सूत्रार्थं कथयति व्याख्याता, वयगतौ अस्मात् असच् सच णित्यर्थः। वायसः तर्हि वय अस णित्वात् उदः वृद्धिः, अतः वायस इति सिद्ध्यति। मूले उक्तं खलु, वायसः काकः, काकस्य नाम इदं भवति, नाम पर्यायशब्दः भवति। व्याख्याता अग्रे उच्यते, बलिभुग्वायसा अपि इत्यमरः। बलिभुक् भवति, कः? काकः इति भावः। अनुष्ठानादिषु
बलिविशेषः क्रियते खलु, नाम अन्नदानादिकं यथा पिपीलिकादिभ्यः अपि क्रियते, तद्वत् काकाय अपि क्रियते। अतः कृत्वा सः बलिभुक् इत्यपि उच्यते इति अमरकोशे अस्ति बहुत्र। ततः अग्रिमं सूत्रं भवति दिवः कित् इति। दिवः इति पञ्चम्यन्तं भवति, कित् इति प्रथमान्तं भवति। एवं खलु। तत्र प्रकृते अपि अत्यविचमीत्यादिसूत्रात् असच् इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति दिवुक्रीडादौ अस्मात् असच् कित् स्यात्, नाम असच् इति प्रत्ययः सच कित् भवति इति भावः। तद्दिव अस् कित्वात् लघुपदगुणः न भवति, अतः दिवस इति सिद्ध्यति। दिवसं दिवसः इत्युक्तं मूले नाम लिङ्गद्वयमपि भवति इति भावः। व्याख्याता कथयति क्लीबे दिवस वासरौ इत्यमरः। क्लीबे अपि भवति, पुंसि अपि भवति, भवतः एतौ शब्दौ। सम्यक्। अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति कृषशलि। मूले पश्यामश्चेत् कृषशलिकलिगर्दिभ्यो भच् इत्यस्ति, प्रत्ययः परिवर्तितः अधुना अभच् प्रत्ययः। तर्हि कृषशलिकलिगर्दिभ्यः इति पञ्चम्यन्तं भवति, अभच् इति प्रथमान्तं भवति। व्याख्यातसूत्रार्थं कथयति कृविक्षेपे श्रुहिंसायां शलगतौ कलशब्दे गर्दशब्दे एभ्यः अभच् प्रत्ययः इत्यर्थः। सम्यक्। तत्र करभः कृधातोः अभचि धातोः गुणः भवति, रपरसन् भवति, अतः कर् अभकरभः। मणिबन्धादाकनिष्ठं करस्य करभो बहिः इत्यमरः इति तत्र उच्यते अमरकोशे। अङ्गविशेषस्यैव नाम भवति। सम्यक्। श्रुधातोः शरभः इति सिद्ध्यति। तस्य व्याख्यात्रा चर्चा न कृता। उष्ट्रस्य नाम भवति शरभः। शलधातोः शलभः पतङ्गविशेषः, कलधातोः कलभः गजशावकः। ततः गर्द इति अस्ति, गर्दधातोः अभचि गर्दभः। एवं खलु। गर्दभः प्रसिद्धः खलु। ततः अग्रे अग्रिमं सूत्रं भवति ऋषिवृषिभ्यां कित् इति मूले व्याख्यायाञ्च। ऋषिवृषिभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति, कित् इति प्रथमान्तं भवति। तत्र कृषु इत्यादिसूत्रात् अभस् इति अभच इति अनुवर्तते। व्याख्यातसूत्रार्थं कथयति ऋषिगतौ ऋषुसेचने आभ्याम् अभच स्यात् स च कित्। एवं खलु। अतः ऋषभ विभक्तिकार्ये कृते ऋषभः इति सिद्ध्यति। एवं खलु। तत्र अनडुहः अपि अयं नाम भवति। ततः अग्रिमः धातुः भवति वृष इति। ततः अभचि अपि तत्र वृषभ इति सिद्ध्यति। प्रत्ययस्य कित्करणम् अत्र अतिदिष्टं वर्तते इति कृत्वा गुणः तु न भवति, नाम लघुपदगुणः तु न भवति। तदेव व्याख्यात्रा उक्तं कित्वा न लघुपदगुणः। अग्रिमं सूत्रं भवति ऋषेर्निल्लुश्च ऋषेर्निल्लुश्च। ऋषेः इति पञ्चम्यन्तं भवति, नित् इति प्रथमान्तं भवति, लुष् इति प्रथमान्तं भवति, च इति च अव्ययं भवति। ऋषिवृषिभ्यां कित् इत्यतः कित्यनुवर्तते, कृषशलि इत्यादिसूत्रात् अभच इति च अनुवर्तते। व्याख्यातसूत्रार्थं कथयति रुषहिंसायाम् अस्मात् अभच। सम्यक्।
नित् कित् स्यात्, नाम नित् अपि भवति, सः किदपि भवति। नित्करणं स्वरार्थं, कित्करणं तु गुणादिबाधार्थं। प्रकृतेर्लुषादेशश्च, प्रकृतिः या वर्तते तस्याः स्थाने लुष इति आदेशः भवति। सम्यक्। लुषभः मत्तदन्तिनी, नाम मत्तदन्ती यः भवति, उन्मत्तः हस्ती गजः यः भवति सः भवति लुषभः इति। सम्यक्। एवं तदेव रुषधातोः स्थाने लुष् इति आदेशः जातः, सिद्धं तावदेव। कित्वात् गुणः न भवति। नित्करणं तु स्वरार्थम्। अग्रिमं सूत्रं पश्यामः। राशिवल्लिभ्याञ्च इत्यस्ति। राशिवल्लिभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। च इति च अव्ययं तत्र भवति। तत्र कृषिशलि इत्यादिसूत्रात् अभच् इति अनुवर्तते। व्याख्यातसूत्रार्थं कथयति। रासृशब्दे वल्लसंवरणे आभ्याम् अभच् स्यात्, स च निदित्यर्थः। सम्यक्। अतः रासधातोः अभचि रासभः इति सिद्ध्यति। गर्दभः इत्येव अर्थः। वल्ल इति धातोः, वल्लधातुः संवरणार्थकः, अभचि सति वल्लभः अर्थात् प्रियः इति उदाहरणं सिद्ध्यति। अग्रिमं सूत्रं भवति जृविषिभ्यां झच् इति। तत्र जृविषिभ्याम् इति पञ्चम्यन्तं भवति, झच् इति प्रथमान्तं भवति। तदेव अत्रापि नैव, अत्र प्रत्ययः परिवर्तितः। अधुना अभचः प्रसङ्गः नास्ति, झच् इति इतः आरभ्य प्रत्ययः वर्तते। व्याख्यातसूत्रार्थं कथयति। जृवयोहानो विषप्रवेशने आभ्यां झच् प्रत्ययः इत्यर्थः। तत्र जरन्तो महिषः इति अस्ति उदाहरणं। कथं झकारः कुतः न श्रूयते इति चेत् कथयति व्याख्यातः। झोन्तः इति झकारस्य अन्तादेशः। झच् चित् वर्तते, तस्य झ अवशिष्यते। जृ झ धातोः गुणः रपरस्सन् भवति। झर् झ, झोन्त इत्यनेन झकारस्य अन्तादेशः। ततश्च नैव, धातुः तु जृ अस्ति खलु। जर् झ, झर् किमस्ति, झर् झ, जर् झ, क्षन्तव्यः, पुनः वदामि। जर् झ, झोन्तः, झर् अन्त् अ, झर् अन्त, झरन्त, झरन्तः महिषः, महिषस्य इदं भवति नाम। तत्र व्याख्यातः एवं वेषन्त इत्यापि, विषधातोः झप्रत्ययः अन्तादेशः। वेषन्तः पल्लवं पल्वलम् इत्युच्यते। पल्वलम् इत्येतस्य नामान्तरं भवति। पल्वलं नाम लघुसरः। व्याख्यातः कथयति। वेषन्तः पल्वलं च अल्पसरः, नाम अल्पसरः। वापी तु दीर्घिका इत्यमरः इत्युच्यते। अस्तु। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। रुहिनन्दिजीवि, मूलसूत्रं पश्यामश्चेत् रुहिनन्दिजीविप्राणिभ्यः शिलाशिषि इत्यस्ति। तत्र रुहिनन्दिजीविप्राणिभ्यः इति पञ्चमी बहुवचनान्तं भवति। ततः षित् इति प्रथमान्तं भवति। आशिषि इति सप्तम्यन्तं पदं भवति। जृविषिभ्यां झच् इत्यतः झच् इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति। रुहबीजजन्मनि टुनदिसमृद्धौ जीवप्राणधारणे प्रपूर्वः अन प्राणेन एभ्यः आशिषि झच्, प्राणेन इति नास्ति, प्राणने, अनप्राणने इति धातु। प्रपूर्वः अनप्राणने एभ्यः आशिषि झच्
स च षित् इत्यर्थः। नाम आशीर्वादार्थे झच् इति प्रत्ययः भवति, स च षित् भवति इति भावः। तर्हि तत्र रुहधातुमादाय उदाहरणं मूले प्रदत्तं दृश्यते। रोहन्तः, तदेव व्याख्याता वदति रोहन्त इति झस्य अन्तादेशे ओधः गुणे रूपम्। अतः वृक्षभेदविशेषः अयं भवति। ततः नन्दधातोः टुनदिसमृद्धौ इति इदितु भवति खलु, इदित्वान्नं भवति। अतः नन्दतः पुत्रः इति अस्ति। जीवधातोः जीवन्तः इति साधितं खलु, औषधम् इति भावः। प्राणन्तः वायुः, प्रौसरपूर्वकात् अन्नधातोः झ अन्तादेशः प्राणन्तः कोऽर्थः वायुः। षित्वान् ङीष रोहन्ति, तदेव व्याख्याता कथयति षित्वफलं दर्शयन् तत्र षिद्गौरादिभ्यश्च इति ङीषि उदाहरणमाह रोहन्तीति इति भवति। एतदर्थं तस्य षित्करणं कृतं सूत्रे। कस्य? झचः इति भावः। यदा झच् प्रत्यये प्रसङ्गः अस्ति खलु अत्रापि। अस्तु, अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति तृभुवहिवसि। मूले सूत्रं समग्रं पठामश्चेत् तृभुवहिवसि भासि साधि गडिमण्डि जिनन्दिभ्यश्च, एते 10 धातवः अत्र वर्तन्ते। तृभु इत्यादि प्रथमं पदं पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति। तत्र तद् जृ विशिभ्यां झच् इत्यतः झच् इत्यनुवर्तते, रुहिनन्दित्यतः षित् इति अनुवर्तते। प्रायः पश्यामः किं कथयति व्याख्याता। कथयति, मूलेपि कथयति खलु, दशभ्यः झच् स्यात् स च षित्, षित्वम् अत्रापि अपेक्षितं स्त्रियां ङीषर्थम्। अस्तु, व्याख्यातसूत्रार्थं कथयति तृप्लवनसन्तरणयोः भूसत्तायां वः प्रापणे वसनिवासे भासृदीप्तौ साधसंसिद्धौ गडसेचने मणिभूषायां जिजये टुनदि समृद्धौ एभ्यः झच् स्यात्, स च षिदित्यर्थः। तरन्त इति प्रथमाधातु तृ इति अस्ति खलु, तरन्तः समुद्रः इति नाम भवति। तरन्ती नौका इति स्त्रियां ङीष् भवति। व्याख्याता कथयति झस्य अन्तादेशः षित्वफलं दर्शितुमाह तरन्ति नौकेति। अग्रिमः धातुः भवति सूत्रे भू। भवन्तः कालः झच् प्रत्ययः, धातोः गुणः अवादेशः, झवन्तः इत्यादिकं। कालस्य नाम भवति भवन्तः। अग्रे धातुः भवति वह, वहन्तः वायुः इति उदाहरणं प्रदत्तं वर्तते। प्राणन्तः इत्यपि पूर्वं गतसूत्रे पठितं, वायोः अर्थे। वसधातोः झचि वसन्तः कः ऋतुविशेषः। भासधातोः झचि भासन्तः कः सूर्यः। सम्यक्। ततः साधधातोः साधसंसिद्धौ इति अस्ति खलु, झचि साधन्तः कः अर्थः भिक्षुः इति। तत्र गडेर्घटादित्वात् मित्त्वं ह्रस्वः अयामन्ताल्वायेतन विष्णुषु इति णेरयः। गडयन्तः जलदः, यतः अग्रिमः धातुः गड अस्ति खलु, अत्र व्याख्याता अपि कथयति गडयन्त इति गडिसेचने अस्मादृण्यन्तात् प्रत्ययः। ननु तर्हि णिचूपदः वृद्धिः कथं न श्रूयते इति इत्यत आह घटादय इति मित्त्वे कृते किमायातमित्यत आह ह्रस्व इति मितां ह्रस्व इत्यनेन इत्यादिः। ननु णेर्णिटिति णेर्लोपः स्यात्, अतः आह अयामन्तेति। एवं मण्डयन्त इत्यपि। गण्डयन्तः इत्यत्र यथा तद्वदेव मण्डयन्त इत्यपि भवति इति भावः। नाम तत्र अयामन्ताल्वायेतन विष्णुषु इत्यनेन अयादेशः भवति इति भावः। अन्मितां ह्रस्व इत्यादिकं च भवति इति भावः। ण्यन्तात् मण्डयन्तः भूषणम् इति रूपं भवति इति भावः।
अग्रिमः मडि धातुः इति तस्य मण्डी एवं निर्देशः कृतः वर्तते खलु, अतः जी धातोः जयन्तः शक्रपुत्रः इति, शक्रस्य पुत्रः जयन्तः, तद् धातोः गुणः अयादेशः जुहोन्तः इत्यादिकं सर्वं पूर्ववत् भवति। अन्तिमः धातुः नन्दी अर्थात् टुनदि, समृद्धौ इति वर्तते खलु, इदित्वा नुमागमः भवति, अतः नन्दी नन्दयन्त इति, अत्रापि तदेव नाम अयामान्ताल्वयेतनविषणिषु इत्यनेन सूत्रेण अयादेशः णेः भवति, नन्दयन्तः नन्दकः भवति इति भावः। अग्रिमं सूत्रं भवति हन्तेर्मुठि च इति, हन्तेः इति पञ्चम्यन्तं, मुट् इति प्रथमान्तं, हि इति तत्र लुप्तप्रथमान्तं, च इति अव्ययपदं भवति। जिरुविषिभ्यां झचि इत्यतः झचि इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति हन हिंसागत्योः अस्मात् झच् प्रत्ययः स्यात्, तस्य मुडागमः धातोर्हिशब्दादेशश्च इति। सम्यक् लक्ष्यं वर्तते हेमन्तः इति, तर्हि हनधातोः झच्, तस्य मुडागमः अन्तादेशः भवति मन्त इति लभ्यते, एवं खलु। यतः अन्तादेशस्तु झकारस्य स्थाने एव, झकारोत्तरवर्ती अकारस्तु तथैव तिष्ठति। सम्यक्, अतः अपि च किमुक्तं तत्र धातोः हि शब्दादेशः, नाम हन इत्येतस्य स्थाने हि इति भवति, ततः गुणः भवति हेमन्त, विभक्तिकारे हेमन्तः, तदेव व्याख्यात्र उक्तं धातोर्हि आदेशे गुणः इति। अग्रिमं सूत्रं भवति बन्देर्नलोपश्च इति। तत्र बन्देः इति पञ्चम्यन्तं भवति, नलोपः इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। तत्र नस्य लोपः नलोपः इति षष्ठी समासः भवति। जिरिविषिभ्यां झचित्यतः झचित्यनुवर्तते। सूत्रार्थः व्याख्यात्र उच्यते भदिकल्याणे, नाम इदित्वा नुमि सति निर्दिष्टः वर्तते मूले। सम्यक्, भदिकल्याणे अस्मात् झच् स्यात्, धातोः इतित्वा लब्धनकारस्य लोपश्च इत्यर्थः, एवं खलु। अतः तस्य नकारस्य लोपोऽपि भवति। अतः भन्द अन्त इत्यवस्थायां नुमालब्धः नकारः लुप्यते प्रकृतसूत्रेणैव, न लोपश्च इत्युक्तम्। अतः भद अन्त भदन्त कोऽर्थः प्रव्रजितः, भदन्तः प्रव्रजितः इति अर्थो भवति। न लोपे झस्यान्तादेशे च रूपम् इति च सिद्धं तत्र भवति। अग्रिमं सूत्रं भवति ऋच्छेररः इति। तत्र ऋच्छेः इति पञ्चम्यन्तं पदं भवति, अरः इति प्रथमान्तं भवति। सम्यक्, तत्र व्याख्यातसूत्रार्थं कथयति ऋच्छगतौ अस्मात् अरप्रत्ययः इत्यर्थः। तत्र ऋच्छ अर अदन्तलक्षणेटापि सति ऋच्छरा इति सिद्ध्यति। तस्य अर्थं कथयति वेश्या, वेश्यायाः कृते व्यवह्रियमाणः शब्दविशेषः ऋच्छरा इति। सम्यक्, व्याख्याता कथयति जर्झरादिशब्दानामपि लोके प्रयोगदर्शनादाः बाहुलकादिति मूले, बाहुलकात् जर्जरझर्झरादयः एतेपि प्रयोगाः अवगन्तव्याः। नाम तत्र जर्ज झर्ज झर्झ परिभाषणहिंसातर्जनेषु इत्यादिभ्यः धातुभ्यः अपि प्रत्ययद्वारा बाहुलकात् जर्जरः जर्झरः इत्यादयः प्रयोगाः सिद्धाः भवन्ति इति भावः। समीचीनं। ततः प्रकृते अन्येपि शब्दाः बहवः अरप्रत्ययान्तः सिद्ध्यन्ति, यथा बदर कदर कदल मन्दर कन्दर शीकर इति
स्वामी दयानन्दसरस्वतीमहोदयेन एते शब्दाः अन्येपि साधिताः दृश्यन्ते। अस्तु, अग्रिमं सूत्रम् अधुना पश्यामः। व्याख्याता इङ्गितं करोति अर्तिकमिभ्रमि। मूलं पश्यामश्चेत् अर्तिकमिभ्रमि चमि देवि वासिभ्यश्चित् इत्यस्ति। अर्तिकमिभ्रमि चमि देवि वासिभ्यः इति पञ्चम्यन्तं भवति, चित् इति प्रथमान्तं भवति। तत्र प्रकृते गतसूत्र ऋच्छेररः इत्यतः अरः इत्यनुवर्तते। सूत्रार्थः उच्यते व्याख्यात्रा ऋगतौ कमुकान्तौ भ्रमो अनवस्थाने चमु अदने दिवुक्रीडादौ वसनिवासे एभ्यः अरप्रत्ययः स्यात् स चिदित्यर्थः चित्तं सुरार्थम्। तर्हि ऋधातोः अर प्रत्ययः सति अररम् इति सिद्ध्यति। नाम धातोः गुणः भवति अर, प्रत्ययः अस्ति अर, अर अर अरर विभक्तिकार्ये कृते अररङ्कपाटम् इति सिद्ध्यति। तदेव कथयति ऋधातोर्गुणे रूपं कवाटमररं तुल्ये। क्वचित् कवाट् इत्यपि पाठः दृश्यते। भ्रातर इत्यनुवृत्तौ देवृदेवरौ इति चामरः। तत्र कोशे अनुवृत्तिप्रसङ्गः उच्यमानः अस्ति एषः इति। नाम देवृदेवरौ इत्यपि अर्थः भवति इति भावः। सम्यक्। तर्हि कमधातोः कमरः कोऽर्थः कामुकः, भ्रमधातोः भ्रमरः कोऽर्थः चमरः, द्विरेफो वा। दिवधातोः लघुपदगुणे सति देवरः, तद् पत्युः भ्राता। वस् धातोः देवी वासी, वासी इति ण्यन्तात् अरप्रत्यये वासरः इति इमानि रूपाणि भवन्ति। सम्यक्। अग्रिमं सूत्रं भवति कुवः क्ररन् इति। कुवः इति तत्र पञ्चम्यन्तं पदं भवति, क्ररन् इति प्रथमान्तं पदं भवति। व्याख्याता कथयति कुशब्दे अस्मात् नाम इत्यस्मात् क्ररन् प्रत्ययः भवति। ककारनकारौ इतौ नाम क्ररन् इत्यत्र ककारस्य संज्ञा भवति, नकारस्य संज्ञा भवति, किम् अवशिष्यते? रर इति खलु अवशिष्यते। अतः कुररः इति सिद्ध्यति। कोऽर्थः? पक्षिभेदः। सम्यक्। कश्चन पक्षी भवति, तस्य इदं नाम भवति कुररः। कथयति कित्वान्न गुणः, अन्यथा कोररः इति भवति स्म इति भावः। अत एव अयं प्रत्ययः अस्मिन् प्रत्यये ककारानुबन्धः योजितः। अग्रे कथयति उत्क्रोशकुररौ समौ इत्यमरः इति अमरकोशे उच्यते। अस्तु, अङ्गिमदि इति अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता। अग्रिमं सूत्रं पश्यामश्चेत् अङ्गिमदिमन्दिभ्य आरन् इत्यस्ति। अङ्गिमदिमन्दिभ्य इति पञ्चम्यन्तं भवति, आरन् इति प्रथमान्तं भवति। सम्यक्। तत्र व्याख्याता सूत्रार्थं कथयति अगिमगि इति दण्डकपठितो गत्यर्थः। दण्डकेन पठितः गत्यर्थकः अगिः। अगिमगि इति दण्डकपठितः। नाम क्वचित् स्थलान्तरे एवं रीत्या अगिमगि इति पाठः दृश्यते इति अभिप्रायः प्रायः अस्य ग्रन्थकारस्य इति चिन्तयामि। गत्यर्थकः अगिः। मदि स्तुतिमोक्षादौ मदीहर्षे, एवं खलु। एभ्यः आरन् स्यात्। मदीहर्षे इति कुतः गृह्यमाणः अस्ति धातुः? मदि इति तु अस्तु,
परन्तु अन्त्यः यः अस्ति मन्दि इति पठ्यमानः वर्तते। तर्हि प्रकृते वस्तुतः मदी इति द्वितीयः स्यात्, यस्य इकानिर्देशः कृतः वर्तते, ईदित् यदि ग्राह्यः। मन्द इति यः वर्तते सः तु इदित् स्यात् खलु, अतः एव इदित्वान् तत्र नुं स्यात्। अतः मदिस्तुत्यादिषु इति मदि इति ग्राह्यः अत्र धातुः। अतः मदीहर्षे इति मदि इति द्वितीयः धातुः अस्ति, सः ग्राह्यः। अन्त्यस्तु मदि इति इदित् ग्राह्यः स्तुत्यादिषु इति अत्र विवेकः कर्तव्यः। अतः व्याख्यात्र सूत्रार्थः यः कृतः तं दृष्ट्वा भ्रान्तिर्मास्तु। अस्तु, तर्हि तत्र प्रथमः धातुः भवति अङ्गि, नाम अगि इति भवति, दित्वान्नं तत्र उक्तः वर्तते। अङ्ग इति भवति, तस्मात् आरन् प्रत्ययः भवति, अङ्ग आर अङ्गार इति सिद्ध्यति। अग्रे भवति मदि मद धातुः, एवं खलु, मदीहर्षे मद आर मदार कोऽर्थः वराहः। अङ्गार नाम अग्निविशेषः, अग्निखण्डविशेषः, अग्नेः खण्डविशेषः। अस्तु, मन्दधातोः आरन् प्रत्यये मन्दार परिजातकः इत्युक्तम्। व्याख्यात्र तु अङ्गार इत्यादि इत्युक्तम्। अस्तु, अग्रिमं सूत्रं भवति गडेः कडचा इति। गडेः इति पञ्चम्यन्तं भवति, कड इति प्रथमान्तं भवति, च इति च अव्ययपदं भवति। अत्रापि अङ्गिमदि इत्यादिसूत्रात् आरन् इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति गडसेचने अस्मात् आरन् प्रत्ययः स्यात्, कडादेशश्च इत्यर्थः। कडारः, तर्हि कड् नैव, गड आरन् धातोः कडादेशः, कड आर कडार, नित्करणं तु सर्वत्र स्वरार्थं। कथयति कडारः कपिलः पिङ्गः पिशङ्गौ कद्रुपिङ्गलौ इत्यमरः। सम्यक् एते अर्थाः भवन्ति। अग्रिमं सूत्रं भवति शृङ्गारभृङ्गारौ इत्यस्ति। प्रथमाविभक्तेः द्विवचनान्तमिदं पदं भवति। व्याख्याता कथयति एते निपात्येते, नाम एते द्वे शब्दस्वरूपे अथवा प्रातिपदिके अत्र निपात्येते इति भावः। अग्रे कथयति निपातनप्रकारमेवाह श्रुभृङ्भ्याम् इति मूले पश्यन्तु, श्रुभृङ्भ्याम् आरन् नुङ्गुघ्रस्वश्च एते सर्वेपि निपात्यन्ते इति भावः। एवं खलु, नाम तत्र श्रु इति धातोः आरन् भवति, तदेव व्याख्याता कथयति श्रुहिंसायां डुभ्रियधारणपोषणयोः आभ्याम् आरन् प्रत्ययः धातुर्नुं ह्रस्वः गुगागमश्च निपात्यते इत्यर्थः। शृङ्गारः रसः, नाम रसविशेषस्य नाम भवति, तर्हि श्रु आर, एवं खलु। ततश्च धातोः ह्रस्वः उमागमः गुगागमोऽपि, एवं खलु, ग आर शृङ्गार इति भवति। शृङ्गारः रसव्याख्यातः शृङ्गारः शुचिरुज्ज्वलः इत्यमरः। भृङ्गार इत्यत्र तथैव भृङ्गार कनकालुका इति च इति एते अर्थाः भवन्ति। तत्र नुं गुक्, अतः आदौ नुं भवति, ततः गुक् इति भवति। सम्यक्, नुं मित् अतः कृत्वा उभयत्र धातुद्वयेपि यः स्वरः अस्ति ततः अनन्तरम् आगत्य तिष्ठति नुं। गुक् कित् इति कृत्वा तस्य अन्ते आगत्य तिष्ठति। अतः नकारस्य गकारस्य, नकारस्य तु अनुस्वारः ततः परसवर्णत्वात् ङकारः उभयत्र, ङकारत्वेन उभयत्र श्रवणं भवति। गुकः तु गकारः उभयत्र अस्ति एव। अतः शृङ्गारः भृङ्गार इति अत्र एतत् शब्दद्वये एते विषयाः निपात्यन्ते इति भावः। सम्यक्, अग्रे सूत्रं भवति
कञ्जिमृजिभ्यां चित् इति। कञ्जिमृजिभ्याम् इति पञ्चमी द्विवचनान्तं भवति, चित् इति प्रथमान्तं भवति। तत्र व्याख्याता कथयति, अपि च प्रकृतसूत्रं प्रति आरन् इति अनुवर्तते। कुतः? अङ्गिमदिमन्दिभ्य आरन् इत्यतः। तत्र मूले कथयति खलु कञ्जिः सौत्रः। व्याख्याता कञ्जधातोर्धातुपाठे अदर्शनादाः सौत्र इति। सौत्रः अयं धातुः भवति। ततः तत्र उच्यते कञ्जारो मयूरः इति। तर्हि कञ्जधातोः आरन् प्रत्यये सति कञ्जार विभक्तिकार्ये कृते कञ्जारः इति सिद्ध्यति। मयूरः इति च तत्र अर्थो भवति। सम्यक्। ततः मृज् इति धातुः अपि वर्तते खलु। मृजूशुद्धौ कथयति आभ्यां व्याख्याता सूत्रार्थं कथयन्नस्ति खलु आदौ। मृजूशुद्धौ आभ्याम् आरन् प्रत्ययः स च चिदित्यर्थः। अस्तु, तर्हि कञ्जारः इति साधितं खलु, मयूरः इत्यर्थः भवति। तुलसीदासप्रयोगः स्मर्यते। कञ्जारुण श्रीरामचन्द्रकृपालुभजमनहरणभवभयदारुणं दारुणं नवकञ्जलोचनकञ्जमुखकरकञ्जपदकञ्जारुणं कञ्जारुणं तस्य नाम तत्र कञ्जार इति शब्द इव श्रूयते। न तत्तु शुद्धे संस्कृते नास्ति तस्य काव्यं तद्। तत्र अवधिः भवति तत्र भाषा। अस्तु, भवतु। परन्तु संस्कृतपदानि अधिकानि। अस्तु, कञ्जारः नाम मयूरः। सम्यक्। ततः मृज धातोः आरन् प्रत्यये मार्जारः, मृजेर्वृद्धिः इत्यनेन वृद्धिः भवति। सम्यक्। मार्जारः ओतुर्बिडालो मार्जार इत्यमरः इति उक्तम्। अस्तु, अग्रिमं सूत्रं भवति कमेः किदुच्चोपधायाः इति। कमेः इति पञ्चम्यन्तं भवति, कित् इति प्रथमान्तं भवति, उत् इति तृतीयं पदं प्रथमान्तं भवति, च इति अव्ययं भवति, उपधायाः इति षष्ठ्यन्तं भवति। कृञ्जिभ्यां चित् इत्यतः चित् इत्यनुवर्तते। अङ्गिमदिमन्दिभ्यश्च मन्दिभ्य आरन् इत्यतः आरन् इति च अनुवर्तते। सूत्रार्थं पश्यामः। व्याख्याता किं कथयति, कमुकान्तौ अस्माद् आरन् प्रत्ययः। सम्यक्। स च कित्। सम्यक्। उपधायाः अकारस्य उकारश्च इति अर्थः। सम्यक्। अतः कम् आर तस्य कित्वं भवति। कं कित्वात् किं भवति, तत्र गुणः न भवति, परन्तु तस्य फलं पश्चादस्ति। यतः आदौ प्रकृतसूत्रेण उपधायाः अकारस्य उकारादेशोऽपि कर्तव्यः। अतः का स्थितिः जाता, कुम् आर कुमार। इदानीम् आरनः कित्वात् कुम् इत्यत्र लघुपदगुणः न भवति, अतः कुमारः इत्येव भवति। तदेव उक्तं कित्वान्न गुणः। सम्यक्। अग्रे सूत्रं पठ्यते तुषारादयश्च। एते निपात्यन्ते, नाम तुषारादिगणे अपि केचन शब्दाः पठ्यन्ते, ते निपात्यन्ते, नाम आरन् प्रत्ययान्ताः निपात्यन्ते इति भावः। तदेव तत्र तुषारः, कासारः, सहारः, आम्रभेदः इति मूले उक्तं खलु। तत्र व्याख्याता कथयति तुषत्तुष्टौ अस्मादारन् कित् कित्वान्न लघुपदगुणः। अन्यथा तोषार इति भवति स्म। कासार इति कासृशब्दकुत्सायां भ्वादिः अस्माद् आरणी रूपं कासारः इति भवति। सरो विशेषोऽपि भवति कासारः। ततः
सहारः कथयति शहमर्षणे कासारः सरसीसरः इत्यमरः अस्तु, परन्तु तद् पूर्वं वक्तव्यं कासारशब्दस्य कथनवेलायां सहार इत्युक्तवान् खलु, तस्य अर्थः मूले उक्तः आम्रभेदः, कश्चन आम्रविशेषः भवति, तस्य नाम भवति सहार इति। तर्हि आम्राणां विविधाः भेदाः अस्मिन् समये एव न, पूर्वस्मिन् समये अपि भवन्ति स्म। सम्यक्। अग्रे सूत्रं पठामः। दीङो नुट च इति भवति अग्रिमं सूत्रं। तत्र दीङः इति पञ्चम्यन्तं भवति, नुट् इति प्रथमान्तं भवति, च इति अव्ययं भवति। अङ्गिमदिमन्दिभ्य आरन् इत्यतः आरन् इत्यनुवर्तते, सूत्रार्थः उच्यते व्याख्यात्रा। दीङ्क्षये अस्मादारन् तस्य नुडागमश्च किदित्यनुवर्तत एव इति। कुतः? कमेः किदुच्चोपधाय इत्यतः तस्मान्न गुणः दीनार इति दीनारेऽपि च निष्कोस्त्री इत्यमरः। सम्यक्। दी आरन्, आरनः आर अवशिष्य दी एवम् एकक्षणं नुट् नुडागमो भवति खलु, एवं प्रत्ययस्य नुडागमः। तद्दी न आर दीनार, सुवर्णाभरणं भवति दीनारः। सम्यक्। अग्रिमं सूत्रं सर्तेरपशुक् इत्यस्ति। सर्तेः इति पञ्चम्यन्तं भवति, अपः इति प्रथमान्तं भवति, शुक् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। व्याख्यातसूत्रार्थं कथयति। सृगतौ अस्मात् अपप्रत्ययः शुक् च धातोरागमः। सम्यक्। रूपं साधनीयमस्ति सर्षपः। तर्हि सृ अप धातोः शुगागमः, धातोः गुणः च सर्ष अप सर्षप विभक्तिकार्ये कृते सर्षपः इति सिद्ध्यति। कथयति प्रत्यये धातोर्गुणः। अग्रे कथयति वनमुद्गे सर्षपेतु इत्यमरः। परन्तु वनमुद्गे इत्युच्यमानमस्ति, परन्तु नाम वने भवति स्म कदाचित् पूर्वं, परन्तु तस्य आहारादिषु प्रयोगः प्रसिद्धः वर्तते। अस्तु। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। उषिकुटिदलि मूले सूत्रं पश्यामश्चेत् उषिकुटिदलिकचिखञ्जिभ्यः कपन् इति अग्रिमं सूत्रं भवति। उषिकुटिदलि कचि खञ्जिभ्यः खजिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति, कपन् इति प्रथमान्तं भवति। व्याख्यातसूत्रार्थं कथयति उषदाहे कुटकौटिल्ये दलविदारणे कवबन्धने खजमन्थे एभ्यः कपन् प्रत्ययः स्यात्। कनापितौ कनाभितौ न ककारस्य नकारस्य च इतसंज्ञा भवति इति भावः। सम्यक्। तत्र रूपं साध्यते। प्रथमम् उषपः। तर्हि उषधातोः कपनि उषप कित्वा न लघुपदगुणः इति कथयति व्याख्याता। नित्वं स्वरार्थं शेषं स्पष्टं, नाम अन्यानि उदाहरणानि स्पष्टानि। अस्तु, उदाहरणानि पश्यामः। उषपः वह्निसूर्ययोः। अस्तु। अग्रे धातुः कः? कुट अपन् कुटपः, मानभाण्डं कुटपः इत्युच्यते। दलधातोः कपन् दलपः कोऽर्थः? प्रहरणं। कचधातोः कपन् कचपं कोऽर्थः? शाकपत्रं। खजधातोः कपन् कोऽर्थः? खजपं क्षन्तव्यं किं रूपं? खजपं कोऽर्थः? घृतम् इति घृतस्य नामान्तरं नूतनं नाम अद्य मया ज्ञातं, खजपम्। अस्तु। कः धातुः तत्र गृहीतः? खजमन्थे। ओहो, मन्थनात् लभ्यते खलु, तत्र स्यात्। अग्रिमं सूत्रं भवति क्वणेः सम्प्रसारणञ्च इति। क्वणेः इति पञ्चम्यन्तं भवति, सम्प्रसारणमिति प्रथमान्तं भवति, च इति अव्ययपदं भवति। उषिकुटीत्यात् सूत्रात् कनप् इत्यनुवर्तते। व्याख्यातसूत्रार्थं कथयति। क्वणशब्दे अस्मात्
कपन् धातुवकारस्य सम्प्रसारणं चेत्यर्थः। तर्हि क्वण कप क्वण अप धातोः सम्प्रसारणाच्च पूर्वरूपम् इत्यादिकं कृत्वा तदेव कथयति व्याख्याता कुणपमिति वकारस्य सम्प्रसारणे उकारे सम्प्रसारणाच्चेत्युकारादयः सम्प्रसारणाच्चेत्युकाराकारयोः पूर्वरूपे रूपं कुणपः शवमस्त्रियामित्यमरः कुणपम् इत्युक्तं खलु मूले, अतः तद् रूपमत्र सिद्ध्यति। शवः इत्यर्थः भवति, दुर्गन्धः इत्यपि अर्थः भवति। ततः अग्रिमं सूत्रं भवति कपश्चाक्रवर्मणस्य इत्यस्ति। कपः इति प्रथमान्तं भवति, चाक्रवर्मणस्य इति षष्ठ्यन्तं भवति। ई चाक्रवर्मणस्य इति अष्टाध्याय्यामपि चाक्रवर्मणाचार्यस्य नाम श्रूयते। तत्र क्वणेः सम्प्रसारणं च इत्यतः क्वणेः इत्यनुवर्तते, न एतत् सूत्रं समग्रमनुवर्तते। तत्र व्याख्याता कथयति क्वणेः सम्प्रसारणम् इत्यनुवर्तते। चाक्रवर्मणस्य मते क्वणधातोः कपप्रत्ययः सम्प्रसारणं चेत्यर्थः। अत्रापि इत्येव रूपम्। कथयति अग्रे चाक्रवर्मणस्य मते क्वणधातोः कपप्रत्ययः सम्प्रसारणं चेत्यर्थः। अस्तु इत्येव रूपम् इति पठिता खलु पङ्क्ति। अग्रे कथयति ननु रूपे विशेषाभावात् किमर्थम् अयम् इत्यत आह, नाम अयमारम्भः कुतः इत्यत आह स्वरे भेद इति कथयति। कनपि नित्स्वरः, अत्र तु नेतिरि भेदः इति भावः। स्वरे भेदः भवति तावदेव। समीचीनम्। अग्रे सूत्रं भवति तत्र व्याख्याता इङ्गितं करोति विटप पिष्टप, मूले सूत्रं पश्यामश्चेत् विटपपिष्टप पोलपाः एते निपात्यन्ते इत्यर्थः। तत्र मूले उक्तवान् खलु किम्, तत्र चत्वारोमी कपन् प्रत्ययान्ताः निपात्यन्ते इति भावः। सम्यक्। तत्र कपनः प्रसङ्गः वर्तते, अतः इदन्निपातनम् उच्यमानं वर्तते। सम्यक्। तत्र व्याख्याते निपातनप्रकारमेवाह विट शब्द इति, विटशब्दे तस्मात् कपनि विटपः इति उदाह्रियते। कोऽर्थः? वृक्षः इत्यर्थः। अग्रे पिष्टप इति अस्ति खलु, व्याख्याता कथयति विटशब्दे अस्मात् कपन् प्रत्यय इति शेषः कित्वान्नगुणः। पिष्टपे आह विशतेरिति। विशतेरादेः पः प्रत्ययस्य तुट् षत्वम् एतद् सर्वं निपात्यते इति भावः। पिष्टपं भुवनं व्याख्याता कथयति विषप्रवेशने इत्यस्मात् कपन् प्रत्ययः कित्वान्नगुणः आदेर्वकारस्य पकारः प्रत्ययस्य तुडागमः निपात्यते इत्यर्थः। अतः किं जायते? पिष्टपं। कोऽर्थः? भुवनम् इति अर्थो भवति इति भावः। सम्यक्। अग्रे विशतेः प्रत्ययादेः इत्वम् इत्यपि उक्तं खलु। तृतीयशब्दः अस्ति विशिप इति। विशिप तदनन्तरम् उलप इति। तर्हि विशिप इत्यत्र किं किम् अस्ति इति कथयति, परन्तु ततः पूर्वं किं कथयति व्याख्याता? कथयन् अस्ति खलु विशतेः पिष्टपे आह विशते। पिष्टपशब्दे तु उक्तवान् खलु विषप्रवेशने इत्यस्मात् कपन् प्रत्ययः कित्वान्नगुणः आदिर्वकारस्य पकारः प्रत्ययस्य तुडागमः निपात्यते इत्यर्थः। व्रश्चेति शब्दे ष्टुत्वे च रूपं सिद्ध्यति। अस्तु। विशपशब्दे कथयति विशिप इति, विशप् इति न विशिपम् इत्यत्र आह विशतेरिति। एवं खलु विशतेः प्रत्ययादेः इत्वं। सम्यक्। अस्तु। विशति इति शब्दचिन्तनमादाय वयं श्वः इत्यतः अग्रे पठिष्यामः अस्य सूत्रस्य उदाहरणम् इदं। सम्यक् भवतु।
मङ्गलं श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहरदिवन्तो श्रूयमाणोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च उणादिप्रकरणस्यास्य तृतीयस्य पादस्य षष्ठ एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।